सहस्रशतनामावलिः। ॐ स्कन्दाय नमः। ॐ गुहाय नमः। ॐ षण्मुखाय नमः। ॐ फालनेत्रसुताय नमः। ॐ प्रभवे नमः। ॐ पिङ्गळाय नमः। ॐ कृत्तिकासूनवे नमः। ॐ शिखिवाहाय नमः। ॐ विषड्भुजाय नमः। ॐ द्विषण्नेत्राय नमः। ॐ शक्तिधराय नमः। ॐ पिशितासप्रभञ्जनाय नमः। ॐ तारकासुरसंहारिणे नमः। ॐ रक्षोबलविमर्दनाय नमः। ॐ मत्ताय नमः। ॐ प्रमत्ताय नमः। ॐ उन्मत्ताय नमः। ॐ सुरसैन्यसुरक्षकाय नमः। ॐ देवसेनापतये नमः। ॐ प्राज्ञाय नमः। ॐ कृपाळवे नमः। ॐ भक्तवत्सलाय नमः। ॐ उमासुताय नमः। ॐ शक्तिधराय नमः। ॐ कुमाराय नमः। ॐ क्रौञ्चधारणाय नमः। ॐ सेनान्ये नमः। ॐ अग्निजन्मने नमः। ॐ विशाखाय नमः। ॐ शङ्करात्मजाय नमः। ॐ शिवस्वामिने नमः। ॐ गणस्वामिने नमः। ॐ सर्वस्वामिने नमः। ॐ सनातनाय नमः। ॐ अनन्तशक्तये नमः। ॐ अक्षोभ्याय नमः। ॐ पार्वतीप्रियनन्दनाय नमः। ॐ गङ्गासुताय नमः। ॐ शरोद्भूताय नमः। ॐ आहूताय नमः। ॐ पावकात्मजाय नमः। ॐ जृम्भाय नमः। ॐ प्रजृम्भाय नमः। ॐ उज्जृम्भाय नमः। ॐ कमलासनसंस्थुताय नमः। ॐ एकवर्णाय नमः। ॐ द्विवर्णाय नमः। ॐ त्रिवर्णाय नमः। ॐ सुमनोहराय नमः। ॐ चतुर्वर्णाय नमः। ॐ पञ्चवर्णाय नमः। ॐ प्रजापतये नमः। ॐ अहर्पतये नमः। ॐ अग्निगर्भाय नमः। ॐ शमीगर्भाय नमः। ॐ विश्वरेतसे नमः। ॐ सुरारिग्ने नमः। ॐ हरिद्वर्णाय नमः। ॐ शुभकराय नमः। ॐ वटवे नमः। ॐ वटुवेशभृते नमः। ॐ पूष्णे नमः। ॐ गभस्तये नमः। ॐ गहनाय नमः। ॐ चन्द्रवर्णाय नमः। ॐ कलाधराय नमः। ॐ मायाधराय नमः। ॐ महामायिने नमः। ॐ कैवल्याय नमः। ॐ शङ्करात्मजाय नमः। ॐ विश्वयोनये नमः। ॐ अमेयात्मने नमः। ॐ तेजोनिधये नमः। ॐ अनामयाय नमः। ॐ परमेष्ठिने नमः। ॐ परब्रह्मणे नमः। ॐ वेदगर्भाय नमः। ॐ विराट्सुताय नमः। ॐ पुलिन्दकन्याभद्रे नमः। ॐ महासारस्वतावृताय नमः। ॐ आश्रिताखिलदात्रे नमः। ॐ चोरज्ञाय नमः। ॐ रोगनाशनाय नमः। ॐ अनन्तमूर्तये नमः। ॐ आनन्दाय नमः। ॐ शिखिण्डकृतकेतनाय नमः। ॐ डम्भाय नमः। ॐ परमडम्भाय नमः। ॐ महाडम्भाय नमः।
ॐ वृषाकपये नमः। ॐ कारणोपात्तदेहाय नमः। ॐ कारणातीतविग्रहाय नमः। ॐ अनीश्वराय नमः। ॐ अमृताय नमः। ॐ प्राणाय नमः। ॐ प्राणायामपरायणाय नमः। ॐ विरुद्धहन्त्रे नमः। ॐ वीरज्ञाय नमः। ॐ रक्तास्याय नमः। ॐ श्यामकन्धराय नमः। ॐ सुब्रह्मण्याय नमः। ॐ गुहाय नमः। ॐ प्रीताय नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ वंशवृद्धिकराय नमः। ॐ वेदवेद्याय नमः। ॐ अक्षयफलप्रदाय नमः। इति श्रीसुब्रह्मण्याष्टोत्तरशतनामावलिः। श्री आञ्जनेयाष्टोत्तरशतनामावलिः। ॐ आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदाय नमः। ॐ सीतादेवी मुद्राप्रदायकाय नमः। ॐ अशोकवनिकाक्षेत्रे नमः। ॐ सर्वमायाविभञ्जनाय नमः। ॐ सर्वबन्धविमोक्त्रे नमः। ॐ रक्षोविध्वंसकारकाय नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशनाय नमः। ॐ परमन्त्रनिराकर्त्रे नमः। ॐ परयन्त्रप्रभेदकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ भीमसेनसहायकृते नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे नमः। ॐ मनोजवाय नमः। ॐ पारिजातद्रुमूलस्थाय नमः। ॐ सर्वमन्त्रस्वरूपवते नमः। ॐ सर्वतन्त्रस्वरूपिणे नमः। ॐ सर्वयन्त्रात्मकाय नमः। ॐ कपीश्वराय नमः। ॐ महाकायाय नमः। ॐ सर्वरोगहराय नमः। ॐ प्रभवे नमः। ॐ बलसिद्धिकराय नमः। ॐ सर्वविद्यासम्पत्प्रदायकाय नमः। ॐ कपिसेनानायकाय नमः। ॐ भविष्यच्चतुराननाय नमः। ॐ कुमारब्रह्मचारिणे नमः। ॐ रत्नकुण्डलदीप्तिमते नमः। ॐ सञ्चलद्वारसन्नद्धलम्बमानशिखोज्ज्वलाय नमः। ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः। ॐ महाबलपराक्रमाय नमः। ॐ कारागृहविमोक्त्रे नमः। ॐ शृङ्खलाबन्धमोचकाय नमः। ॐ सागरोत्तारकाय नमः। ॐ प्राज्ञाय नमः। ॐ रामदूताय नमः। ॐ प्रतापवते नमः। ॐ वानराय नमः। ॐ केसरीसुताय नमः। ॐ सीताशोकनिवारकाय नमः। ॐ अञ्जनागर्भसम्भूताय नमः। ॐ बालार्कसदृशाननाय नमः। ॐ विभीषणप्रियकराय नमः। ॐ दशग्रीवकुलान्तकाय नमः। ॐ लक्ष्मणप्राणदात्रे नमः। ॐ वज्रकायाय नमः। ॐ महाद्युतये नमः। ॐ चिरञ्जीविने नमः। ॐ रामभक्ताय नमः। ॐ दैत्यकार्यविघातकाय नमः। ॐ अक्षहन्त्रे नमः।
ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किणीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमादनशैलस्थाय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुरार्चिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ वार्धिमैनाकपूजिताय नमः ॐ कबलीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महिरावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागधीशाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवननगाहर्त्रे नमः ॐ शुचये नमः ॐ वाङ्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमिप्रमथनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमदापहृते नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः ॐ वज्रदंष्ट्राय नमः ॐ वज्रनखाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः ॐ इन्द्रजित्प्रहितामोघब्रह्मास्त्रविनिवारकाय नमः ॐ पार्थध्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवा दुरन्धराय नमः श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम् ऋषयोचुः सर्वशास्त्रार्थतत्त्वज्ञः सर्वलोकोपकारक वयं चातिथयप्राप्ता आतिथेयोऽसि सुव्रत ज्ञानदानेन संसारसागरात् तारयस्व नः कलौ कलुषचित्ताये नरः पापरतः सदा केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनात् इष्टसिद्धिकरं पुण्यं दुःखदारिद्र्यनाशनं सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि।
वचः। ॐ श्रीसुब्रह्मण्यसहस्रनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता सरजन्माक्षय इति बीजं शक्तिधरोक्षय कार्तिकेय इति शक्तिः क्रौञ्चधर इति कीलकम् शिखिवाहन इति कवचम् षण्मुखाय इति ध्यानम् श्रीसुब्रह्मण्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितम् बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितम् कर्णालम्बितकुण्डलप्रविलसत्कण्डस्थलाशोभितम् काञ्चीकङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयम् ध्यायेदीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहम् खेटं कुक्कुटमङ्कुशं च वरदं पासं धनुश्चक्रकम् वज्रं शक्तिमसिं च शूलमभयं दोर्भिद्धृतं षण्मुखम् देवं चित्रमयूरवाहनगतं चित्राम्बरालङ्कृतम् स्तोत्रम् अचिन्त्यशक्तिरनघस्त्वक्षोभ्यस्त्वपराजितः अनाथवत्सलो मेघस्त्वशोकोऽप्यजरो भयः अत्युदारो ह्यगहरस्त्वग्रगण्यो द्विजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनन्तमोक्षदो नादिरप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रधुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अचञ्चलोऽमरस्तुत्यो ह्यकलं कोमितासनः अग्निभूरनवद्याङ्गो ह्यद्भुतोऽभीष्टदायकः अतीन्द्रियो प्रमेयात्मा यदृश्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्य आढ्यागमसंस्तुतः आत्मसंरक्षणस्त्वाद्य आनन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरद आनन्द्यात्तफलप्रदः आश्चर्यरूपानन्द आपन्नातिविनाशनः इभवक्त्रानुजस्त्विष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलद इष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्रीसपुत्र ईप्सितार्थप्रदायकः इति भीतिहरश्चेत्य ईशणात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः उच्छृम्भ उद्भवश्चोग्र उदक्रश्चोग्रलोचनः उन्मत्त उग्रशमना उद्वेगज्ञोरगेश्वरः गुरुप्रभावश्चोदीर्ण उमापुत्र उदारदेहि ऊध्वरेतस्सुतस्तोध्वगतिदस्तो च पालकः पूजितस्तोध्वगस्तोध्व ऊध्वलोकैकनायकः पूजावानोचितोदार ऊचितोचितशासनः ऋषिदेवगणस्तुत्यरुणत्रयविमोचनः ऋजुरूपो ह्युजुकर ऋजुमार्गप्रदर्शनः ऋतम्भरो ऋजुप्रीतऋषभ्रस्तृतितस्तृतः लुलितोद्धारको लूतभवपाशप्रभञ्जनः येणाङ्गधर सत्पुत्र एकयेनो विनाशनः ऐश्वर्यदश्चैन्द्रभोगे चैतिह्यश्चैन्द्रवन्दितः ओजस्वी चौषधिस्थानमोजोदश्चौदनप्रदः औदार्यशील औमेय औग्रौन्नत्यदायकः औदार्य औषधकर औषधं चौषधाकरः अंशुमानं सुमालीट्य अम्बिकातनयो नदः
अन्धकारिसुतोऽन्धत्वहारी चाम्बुजलोचनः अस्तमायो मराधेशो ह्यस्पष्टोस्तोकपुण्यदः अस्तामित्रोऽस्तरूपश्चास्खलत्सुगतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चदारणः कामदः कारणं काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुक्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गक्लमहरः कुशलः कुक्कुटध्वजः कुशानुसम्भवः क्रूरः क्रूरज्ञः कलितापः कामरूपः कल्पतरुः कान्तः कामितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषज्ञः क्रियाशक्तिः कठोरः कवचीकृति कोमलाङ्गः कुशप्रीतः कुत्सितज्ञः कलाधरः ख्यातः खेटधरः खड्गे खट्वाङ्गी खलनिग्रहः ख्यातिप्रदः खेचरेशः ख्यातेः खेचरस्तुतः खरतापहरस्वस्थः खेचरः खेचराश्रयः खण्डेन्दुमौलितनयः खेलः खेचरपालकः खस्तलः खण्डितार्कश्च खेचरी जनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः गतिप्रदो गुणनिधिः गम्भीरो गिरिजात्मजः गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः गोधरो गहनो गुप्तो गर्वज्ञो गुणवर्धनः गुह्यो गुणज्ञो गीतिज्ञो गतातङ्को गुणाश्रयः गद्यपद्यप्रियो गुण्यो गोस्तुतो गगनेचरः गणनीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो घृणिनिधिः घनगम्भीरघोषणः घण्टानादप्रियो घोषो घोराघौघविनाशनः घनानन्दो घर्महन्ता घृणावान् घृष्टिपातकः घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः घटितैश्वर्यसन्दोहो घनाथो घनसङ्क्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्च फलद्युतिः चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः चित्रकेलिश्चित्रतरश्चिन्तनीयश्च मत्कृतिः चोरज्ञश्चतुरश्चारुश्चामीकरविभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनूभवः छादिताङ्गश्चत्महन्ता छेदिताखिलपातकः छेदीकृततमक्लेशश्छत्रीकृतमहायशाः छादिताशेषसन्तापश्चुरितामृतसागरः छन्नत्रैगुण्यरूपश्च छातेहश्चिन्नसंशयः छन्दोमयश्चन्दगामी छिन्नपाशश्च विच्छदः जगद्धितो जगत्पूज्यो जगज्येष्ठो जगन्मयः जनको जाह्नवीसूनुज्जितामित्रो जगद्गुरुः जये जितेन्द्रियो जैत्रो जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्कासो जनलोचनशोभनः जनेश्वरो जितक्रोधो जनजन्मनिबर्हणः जयदो जिन्तुतापज्ञो जितदैत्यमहाव्रजः जितमायो जितक्रोधो जितसङ्गो जनप्रियः झञ्झानिलमहावेगो झरिताशेषपातकः झच्छरीकृतदैत्यौघो झल्लरीवाद्यसम्प्रियः ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनुत्तविभवः टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमोरविः
धौकितामरसंदोहो ढुण्ढुविघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः त्रिदशेषस्तारकारिस्तापज्ञस्तापसप्रियः तुष्टितस्तुष्टिकृत्तीक्ष्णस्तपोरूपस्त्रिकालवित् स्तोतास्तव्यस्तवप्रेतस्तुतिस्तोत्रं स्तुतिप्रियः स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्थविष्ठस्थविरस्थूलस्थानदस्थैर्यदस्थिरः दान्तोदयापरो दाता दुरितज्ञो दुरासदः दर्शनीयो दयासारो देवदेवो दयानिधिः दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभितः दुर्धरो निरहंकारो निर्मोहो निरुपद्रवः नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः निरवध्यो निरेहश्च निर्दशो निर्मलात्मकः नित्यानन्दो निज्जरेशो निस्सङ्गो निगमस्तुतः निष्कण्टको निरालम्बो निष्प्रत्यूहो निरुद्भवः नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः नेता निधिर्नैकरूपो निराकारो नदीसुतः पुलिन्दकन्यारमणः पुरुजित्परमप्रियः प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः पुण्योदयः परं ज्योतिः पुण्यकृत् पुण्यवर्धनः परानन्दः परतरः पुण्यकीर्तिः पुरातनः प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः प्रणतातिहरः पूर्णः पार्वतीनन्दनः प्रभुः पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः प्रसन्नः परमस्पष्टः परः परिबृढः परः परमात्मा परब्रह्म परार्थः प्रियदर्शनः पवित्रः पुष्टिदः पूर्तिः पिङ्गलः पुष्टिवर्धनः पापहारी पाशधरः प्रमत्तासुरशिक्षकः पावनः पावकः पूज्यः पूर्णानन्दः परात्परः पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः प्राणदः प्राणिजनकः प्रदिष्टः पावकोद्भवः परब्रह्मस्वरूपश्च परमैश्वर्यकारणम् परस्थितः पुष्टिकरः प्रकाशात्मा प्रतापवान् प्रज्ञापरः प्रकृष्टार्थः पृथुः पृथुपराक्रमः फणीश्वरः फणिवरः फणामणिविभूषणः फलदः फलहस्तश्च फुल्लाम्बुजविलोचनः फडच्चाटितपा
दैत्यविनाशकः बिलद्वारान्तरालस्थो बृहच्छक्तिधनुद्धरः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहद्धनुः भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजिष्णुर्भावनो भक्ता भीमो भीमपराक्रमः भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः भवतापप्रशमनो भोगवान् भूतभावनः भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः भूरिभोगप्रदो भद्रो भजनीयोऽभिषग्वरः महासेनो महोदारो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महोत्साहो महाबलः महाभोगी महामायी मेधावी मेखली महान् मुनिस्तुतो महामान्यो महानन्दो महायशाः महोचितो माननिधिर्मनोरथफलप्रदः महो विशिष्टो विक्रमो विभुः विबुधाग्रचरो वस्यो विकल्पपरिवर्जितः विपाशो विगतातङ्को विचित्राङ्गो विरोचनः विद्याधरो विशुद्धात्मा
शुभदः शर्मशिष्टेष्ट शुभलक्षणः शान्तः शूलधरः श्रेष्ठः सिद्धसङ्कल्पः सिद्धसाधुः क्षितिभृन्नाथ तनया मुखपङ्कजभास्करः शताहितक्षरक्षन्ताक्षतदोषक्षमानिधिः शपिताखिलसन्तापक्षपानाथ समाननः इति नाम्नां सहस्राणि षण्मुखस्य च नारद यत्पठेत् शृणुयाद्वापि भक्तियुक्तेन चेतसा स सत्यो मुच्यते पापैर्मनोवाक्काय सम्भवैः आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यविवर्धनं वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपेत् सुधीः इति स्कन्दपुराणे ईश्वरप्रोक्ते ब्रह्मनारदसंवादे श्रीसुब्रह्मण्यसहस्रनामस्तोत्रम्।
हनुमत्सहस्रनामस्तोत्रम्। अस्य श्रीहनुमत्सहस्रनामस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः। श्रीहनुमान् महारुद्रो देवता। ह्रीं श्रीं ह्रौं ह्रां बीजं श्रीमिति शक्तिः। किलकिलबुबुकारेण इति कीलकम् लङ्काविध्वंसनेति कवचम्। मम सर्वोपद्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे जपे विनियोगः। ध्यानम् प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनम् सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतम्। गोष्पदीकृतवाराशिं पुच्छमस्तकमीश्वरम् ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितम्। वामहस्तसमाकृष्टदशास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। स्तोत्रम्। हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो न योजरः। अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः। धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः। पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः। शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः। पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः। अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयः। आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणप्रकृतीश्वरः। विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः। विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः। विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः। प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः। बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः। अञ्जनासूनुरव्यक्रो ग्रामस्यान्तो धराधरः। भूर्भुवस्वर्महल्लोको जनो लोकस्तपोव्ययः। सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः। शिवधर्मप्रतिष्ठाता रामेष्टः फल्गुनप्रियः। गोष्पदीकृतवारीशः पूर्णकामो धरापतिः। रक्षोज्ञः पुण्डरीकाक्षः शरणागतवत्सलः। जानकी प्राणदाता च रक्षः प्राणापहारकः। पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः। द्रोणहर्ता शक्तिनीता शक्तिराक्षसमारकः। अक्षज्ञो रामदूतश्च शाकिनी जीविताहरः। बभूकारहता रातेर्गर्वपर्वतमर्दनः। हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः। जगन्नाथो जगन्नेता जगदीशो जनेश्वरः। जगत्श्रितो हरिश्रीशो गरुडस्मयभञ्जकः। पार्थध्वजो वायुपुत्रः सितपुच्छोमितप्रभः। ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः। सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः। कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः। सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः। कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः। उदधिक्रमणो देवः संसारभयनाशनः। वालिबन्धनकृत् विश्वजेता विश्वप्रतिष्ठितः। लङ्कारिकालपुरुषो लङ्केशगृहभञ्जनः। भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः। श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः। कृष्णः कृष्णस्तु तस्शान्तः शान्तिदो विश्वभावनः। विश्वभोक्ताथमारज्ञो ब्रह्मचारी जितेन्द्रियः। ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलाहतराक्षसः। समीरतनुजो वीरो वीरमारो जयप्रदः। जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः।
पुण्यकीर्तिः पुण्यकीर्तिर्जगत्पावनपावनः देवेशो मितरो माधरामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्यरातिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीता जीवनहेतुकः रामध्याये हृषीकेशो विष्णुभक्तो जटीवले देवारिदर्पहाहोता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी घनशोकोत्थतापहर्ता पराशरः वाङ्मयः सदसद्रूपः कारणं प्रकृते परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबुद्धो यातु धानरिपुप्रियः छायापहारी भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पे विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निर्ऋतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रकुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुः केतुर्मरुत्ताता धाता हर्ता समीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधा हविकव्यं हव्यवाहः प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उट्टीनोटीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तरः विपाप्मा निष्कलङ्कोऽथ महान् महदहं कृतिः खं वायुः पृथिवी चापो वह्निर्दिक् कालयेकलः क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उद्गीतो वेदाङ्गो वेदपारगः प्रतिग्रामस्थितः सत्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमः पुण्यश्लोकः पुरारातिः मतिमान् सर्वरीपतिः कल्किलारावसन्त्रस्तः भूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म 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 पुरातनः एको नेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तामोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वरः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदः बृहद्भक्तिर्बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च
श्रीसो दिव्यौषधिवसः खगः शाखामृगः कपीन्द्रोऽथ पुराणप्राणचञ्चुरः चतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनादिनिधनो व्यासो वैकुण्ठपृथिवीपतिः अपराजितो जितारातिः सदानन्ददयीशिता गोपालो गोपतिर्योद्धा कलिस्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिश्चितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखे सुखं सुखप्रदो नागो महेशकृतसंस्थवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसो रसज्ञः सन्मानो रूपं चक्षुश्रुतिरवः घ्राणं गन्धस्पर्शनं च स्पर्शो हिंकारमानगः नेति नेतेति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठश्च्यवनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रयितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास्यः सहस्राक्षः सहस्रपात् कामजित् कामदहनः कामः काम्यफलप्रदः मुद्रोपहारी रक्षोज्ञक्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुभक्तो भक्ताभयप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधे महाभागो महाभर्गो महद्धितः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्घनः सिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थः सिद्धिदः सिद्धः सङ्कल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताभिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोत्रस्वराश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः सप्तच्छन्दोनिधिः सप्तच्छन्दः सप्तजनाश्रयः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखलीकवची खड्गी भ्राजिष्णुजिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टहन्ता नियमिता पिशाचग्रहशातनः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेत्रस्य तक्रतुः शतमन्युस्तुतस्तुत्यस्तुतिस्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदावो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो धाता
तत्त्वविद्याविशारदः अमोघो मोघवृष्टिश्चाभीष्टदो निष्टनाशनः अर्थो नत्थापहारी च समर्थो रामसेवकः अर्थी धन्यो सुरारातिः पुण्डरीकाक्षात्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुः कृत्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिशयः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतोदान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुधनस्येषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेताघनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः क्लीक्लीरावः तारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवक्त्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टोऽथ चञ्चलः स्वस्थस्त्वस्वास्थ्यः दुःखसाधनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गः सहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः सितिकण्ठश्च सहायः सहनायकः अस्थूलस्त्वननुर्भर्गो देवसंश्रुतिनाशनः अध्यात्मविद्यासारश्चाप्यध्यात्मकुशलः सुधीः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवश्रुतिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृ मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बोष्ठः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्दविग्रहो नल्पनाशनः फाल्गुनीसूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयोनिर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखसिद्धसंस्तुतः परमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितधर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोजिष्णुग्रसिष्णुस्थाणुरेव च हरिरुद्रानुकृतृक्षकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी कृतपूर्णः कपालभृत् अनुकूलोक्षयोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथस्त्रक्षः प्रभुदृढः अष्टाङ्गयोगफलभूः सत्यसन्धः पुरुष्ठुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृकोरं जनोध्वजः योगिनी वृन्दवन्द्यश्रीशत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियवपुद्रुतदण्डोदशात्मकः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धप्रमोद आनन्दः सप्तजिह्वपतिधरः नवद्वारपुराधारः प्रत्यग्रः सामगायनः षट्चक्रधामा स्वर्लोकभयहृन्मानदो मदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः
पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसते भीमः सर्वदुष्टनिबर्हणः ओजस्वामी जलस्वामी शूलीमाली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्षरक्षो भूतप्रभञ्जनः सत्यो जातः कामगते ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमश्रीपरिवारः श्रीभूरुग्रश्च कामधुक् सदा गतिर्मातरिष्वा रामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः तारको भगवांस्त्राता स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीरामपादसेवाधुरन्धरः इदं नाम सहस्रं तु योधीते प्रत्यहं नरः दुःखौ नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरं वश्यं चतुर्विधं तस्य भवत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठनादस्य दृश्यं तेज त्रिपक्षतः अश्वत्थमूले जपतां नास्ति वैरिकृतं भयं त्रिकालपठनादस्य सिद्धिः स्यात् करसंस्थिता ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठेन्नरः ऐहिकामुष्मिकांसोऽपि लभते नात्र संशयः सङ्ग्रामे सन्निविष्टानां वैरिवित्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयेत्वा समाहितः सर्वान् कामानवाप्नोति वायुपुत्रप्रसादतः इति श्रीहनुमत्सहस्रनामस्तोत्रम्।